ଘିଅ ଯୋଗାଡ଼ କରିଥାଅ। अधिक्राप्नोकारिसन् विष्णुरसस्य वाजिनः सुरभिन्नमुखाकृत प्रणगायं सीतारिषत। ॐ नमः शिवाय नमः शिवाय सहिताय सिद्धेश्वर महादेवाय दधिस्नानं समर्पयामि। ଆରେ ସଞ୍ଜୟ, ଆଜି ଗାଡ଼ିଟା କୋଉଠି ରହିଲା? ବାହାରକୁ ଯାଇ। ବାହାରେ ଏ ଭିତରେ ଅଛି, ଦେଖ କୋଉଠି। ସେ କୋଣରେ ଦେଖିବ ଆଳତି କାଠି ଅଛି କି? ଆଳତି କାଠି, ଆଳତି କାଠି ସେଇ କୋଣରେ ଦେଖ। ଶିବାୟ ମହାମୃତ୍ୟୁଞ୍ଜୟାୟ ସ୍ନାनं ସମର୍ପୟାମି। ଅଛି କଣ? କମଳା କମଳା ସେଉ। ହଁ, ସବୁ ସେଇ କରେ ଅଛି ଥାଳିରେ। ଟିକେ ଭୋଗ ପାଇଁ ରଖିଥିବେ, ଦିଅ ଦିଅ, ମଉସା ଭୋଗ ପାଇଁ। ସେଉଟା ଟିକେ ତଳେ ଏମିତି ବାଡେଇ ଦେଲେ ରସ ଟିକେ। ଜୟ ଶ୍ରୀ। ଏଟା ଭିଡ଼ିଓ କରୁଛ ତ? ଶିବ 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 ଖାଦ୍ୟ ପଇସା ॐ त्र्यम्बकं यजामहे सुगन्धिं उर्वारुकमिव प्रत्यरमक्षां त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुख्यममृतात्। ॐ स्वः भुवः भूः सः जुं भं भुं ईशानं जदिभ्यो वरं नानारत्नविभूषितं मृगमुदामोदाङ्गिकमचन्दनं पुष्पं च धूपं तथा दीपं दीपदयानिधं पशुपतिहुत्कलपितं गृहीत्वा यशं भक्ष्यं पञ्चविधोपयोदधितं रम्भाफलं पानकं गानमहितं जलं रुचिकरं कर्पूरखण्डोदलं तम्बूलमनसामया विरचितो भक्त्या प्रभो श्रीगृह वीणावीणि मृदङ्गकाहलागीतं जनवृद्धं तथा साष्टाङ्गं प्रणति सुद्रिबहुविधाहितं समस्तं मया शङ्कलपीतसमरपिहं तव विभो पूजा गृहाणं रवम् आत्मं गिरिजामति सहतरा प्राणा शरीरं गृहं पूजादिविषय बभूकरचना निद्रा समाधि स्थिते त्राणि सर्वाङ्गिरो जज्जत कर्म करोमि तं दखिलं शम्भो तवाराधनं कृतं वा कायकर्मजं वा श्रवणनयनजं वा मानसं वापराधनं विहितम् अविहितं वा सर्वमेकमस्वा। जय जय करुणादे श्री महादेव शम्भ। सन्तं पद्मासनस्थं करमुकुटं पञ्चभक्तं च नेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षवागीभन्दं नागं पाशं वामभागे नानालङ्कारमणिनभं नौमि तत्त्वं द्राक्षं। प्राणेयामलबिन्दकुन्दधवलं गोक्षीरफेनं प्रभं भस्माकं मगनं मदेहदहनं ज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुतगणैस्तुतिपरैरभ्यर्चिता ज्योतिभिः सकलं कलङ्करहितं सम्भुर्मुखं पश्चिमं कालसम्भ्रमरञ्जनं हे चन्द्रचूडमदनन्दकशूलपाणेस्थाने गिरीशु गिरिकेश महेश शम्भो संसार दुःखदहनो जगदीश रक्षो संसार दुःखदहनो সেটা না সেটা ঢালা রক্ষো তার সেটা পাদ পাদ ସେ ବଡ଼ ଡାଳିଟା କଣ ହେଲା? ବଡ଼ ଡାଳିଟା ଦେଲେ କରକୁ ମାଗିବ ନା ସିଆଡ଼େ ଥୋଇଲେ କଣ? ଟିକେ ଧୋଇଦିଅ ସେଇ ବାଲ୍ଟି ଚନ୍ଦନ ଭସ୍ମ ଟିକେ ଦେଇଦିଅ। ଚନ୍ଦନ ଭସ୍ମ ପରେ ଚନ୍ଦନ ଭସ୍ମ ଟିକେ ସିନ୍ଦୁର ଅଛି ଅଛି ଦେବା। ଚନ୍ଦନ ଆଣିଛନ୍ତି ନା ଦେବି ଏଠି? ଲାଗିଛି ନା। ओम हं जुं सं भूर्भुवः ହଁ ସିନ୍ଦୁର ଅଛି। ଏଥର ସୂତାଟା ଗୋଳେଇ ଆଣିବ। ସୂତାଟା ଯୋଉ ଶେଷକୁ ଗୋଳେଇ ଆଣିବ। ଏ ସିନ୍ଦୁର ଶେଷ ଦେବ। ଏଇଟା ଖୋଲିଲ ପୁରା ମହାପୂର୍ଣ୍ଣ ସ୍ନାନ ମହାସ୍ନାନ। ସେ ହୁକରୁ କାଢ଼ ହୁକରୁ କାଢ଼। ଓଲଟେଇ ଦିଅ।